ॐ शिवाय नमः ॐ महेश्वराय नमः ॐ शम्भवे नमः ॐ पिनाकिने नमः ॐ शशिशेखराय नमः ॐ वामदेवाय नमः ॐ विरूपाक्षाय नमः ॐ कपद्दिने नमः ॐ नीललोहिताय नमः ॐ शङ्कराय नमः ं सोलपानिने नमः वों कट्वाङ्गिने नमः ओं विष्णुवल्लभाय नमः वो सिपिविष्टाय नमः ओं अम्बिकानादाय नमः ओं श्रीकण्ठाय नमः वों भक्तवत्सलाय नमः वों भवाय नमः ओं शर्वाय नमः वों त्रिलोकेशाय नमः ॐ सितिकण्ठाय नमः ॐ शिवाप्रियाय नमः ॐ ॐग्राय नमः ॐ कपालिने नमः ॐ कामारिणे नमः ॐ अन्धकासुरसूदनाय नमः ॐ गङ्गाधराय नमः ॐ ललाटाक्षाय नमः ॐ कालकालाय नमः ॐ कृपानिदये नमः ीमाय नमः ॐ परशुहस्ताय नमः ॐ मृगपाणिने नमः ॐ जटाधराय नमः ॐ कैलासवासिने नमः ॐ कवचिने नमः ॐ कठोराय नमः ॐ त्रिपुरान्तकाय नमः ॐ वृषाङ्काय नमः ॐ वृषभारूढाय नमः ॐ भस्मोद्दूलिविग्रहाय नमः ॐ सामप्रियाय नमः ॐ सर्वमयाय नमः ॐ त्रयीमूर्तये नमः ॐ अनीश्वराय नमः ॐ सर्वज्ञाय नमः ॐ परमात्माय नमः ॐ सोमसूर्याग्निलोचनाय नमः ॐ हविषे नमः ॐ यज्ञमयाय नमः ॐ सोमाय नमः ॐ पञ्चवक्त्राय नमः ॐ सदाशिवाय नमः ॐ विश्वेश्वराय नमः ॐ वीरभद्राय नमः ॐ गणनादाय नमः ॐ प्रजापतये नमः ॐ हिरण्यरेताय नमः ॐ दुर्दर्शाय नमः ॐ गिरिशाय नमः ॐ गिरीशाय नमः ॐ अनगाय नमः ॐ भुजङ्गभूषणाय नमः ॐ वर्गाय नमः ॐ गिरिध्वनिने नमः ॐ गिरिप्रियाय नमः ॐ कृत्तिवासाय नमः ॐ पुरारातये नमः ॐ भगवते नमः ॐ प्रमदादिपाय नमः ॐ मृत्युञ्जयाय नमः ॐ सूक्ष्मतनवे नमः ॐ जगद्व्यापिने नमः ॐ जगद्गुरवे नमः ॐ व्योमकेशाय नमः ॐ महासेनजनकाय नमः ॐ चारुविक्रमाय नमः ॐ रुद्राय नमः ॐ भूतपतये नमः ॐ स्थानवे नमः ॐ अहिर्बुध्नाय नमः ॐ दिगम्बराय नमः ॐ अष्टमूर्तये नमः ॐ अनेकात्माय नमः ॐ सात्विकाय नमः ॐ शुद्धविग्रहाय नमः ॐ शाश्वताय नमः ॐ खण्डपरसवे नमः ॐ अजाय नमः ॐ पाशविमोचकाय नमः ॐ मृडाय नमः ॐ पशुपतये नमः ॐ देवाय नमः ॐ महादेवाय नमः ॐ अव्ययाय नमः ॐ हरये नमः ॐ पुषदन्तभिदे नमः ॐ अव्यग्राय नमः ॐ दक्षाध्वर नमः ॐ हराय नमः ॐ भगनेत्रभिदे नमः ॐ अव्यक्ताय नमः ॐ सहस्राक्षाय नमः ॐ सहस्रपादवे नमः ॐ अपवर्गप्रदाय नमः ॐ अनन्ताय नमः ॐ तारकाय नमः ॐ परमेश्वराय नमः